नमस्कारः। नमः सर्वेभ्यः। नमस्कारः सर्वे। इदानीं आरम्भं कुर्मः। अध्यापकः अपि समावेतः। सर्वेभ्यः नमो नमः। वयं सर्वे म्यूट् स्थित्वा आदौ ध्येयमन्त्रस्य उच्चारणं कुर्मः। ध्येयमन्त्रः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अद्यतनकक्षायाम् अध्यापिकायाः पदेन विराजमानाभूत् डॉक्टर साधना शर्मा महाभाग्या, या स्वस्य अनुग्रहकिरणैः अस्माकम् अध्ययनमार्गं प्रकाशयन्ति। तस्याः सान्निध्येन वयं सर्वे विशेषं सौभाग्यं प्राप्नुमः। तस्याः विशेषता अस्ति तस्याः मातृभाषा संस्कृतं, यस्याः DNA मध्ये अपि संस्कृतव्याकरणस्य व्याकरणदर्शनचिन्तनविकासाय अनुसन्धानात् समृद्धये च चेतना विद्यते। एतादृश्या पाणिनीयपरम्परापोषिता व्याकरणसाहित्यन्यायवेदान्तादिशास्त्रेषु कृतभूरिपरिश्रमा साहित्य नूतनशब्दनिर्माणे अनुवादे च पारङ्गता। व्याकरणशास्त्रस्य प्रक्रियायां निष्णाता महाभाष्यकनिका भूषण शेखर मंजूषा शब्दरत्न आदि विद्गशास्त्रेषु पितृगुरुचरणमुखादाशीषात् च अविरलगति प्राप्ता महद्वैयाकरणाः। महोदया 2013 तः ऑल इंडिया रेडियो मध्ये संस्कृतानुवादिका वार्तावाचिका साप्ताहिक वार्तानिर्देशिका वार्तावल्याः प्रवाचिका च इत्युक्ते संस्कृत न्यूज़ रीडर एंड ट्रांसलेटर ऑल इंडिया रेडियो आकाशवाणी दिल्ली दूरदर्शनम एंड एंकर इन साप्ताहिकी। महोदया 2013 तः 19 पर्यन्तं केन्द्रीय संस्कृत विश्वविद्यालय जयपुर परिसरस्य व्याकरणविभागस्य असिस्टेंट प्रोफेसर रूपे कार्यं कृतवती। 2019 तः महोदया कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये संस्कृत व्याकरण विभागस्य असिस्टेंट प्रोफेसर पीजी डिपार्टमेंट मध्ये कार्यं कुर्वन्ती अस्ति। अस्माकं महत् सौभाग्यमेव यत् वयम् एतादृश्याः विदुष्याः महोदयाः सान्निध्ये अध्ययनस्य अवसरं प्राप्तवन्तः। प्रणतिपुरस्सरम् अस्माकं कक्षायां भवतीं हार्दं स्वागतं व्याहरामि। पत्राचारस्य कक्षारम्भाय भवत्यां प्रति अहं विनयं निवेदयामि। महोदया कृपया अस्माकं निवेदनं स्वीकरोतु। महोदया माइक्रोफोन म्यूट। सीतानाथ समारंभां रामानन्दार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्पराम्। अत्र समुपस्थिताः येऽपि विद्वांसः पुनः दक्षिणप्रान्तसंस्कृतभारत्याः
कार्यकर्तारः असम विश्वविद्यालये सह आचार्यपदे कार्यरताः नाना शास्त्र विशारदाः डॉक्टर गोविंद शर्मा महोदयाः इतोपि निपुणतया कुशलतया या संचालनं करोति ताभ्यः पुनः अत्र समुपस्थितेभ्यः सर्वेभ्यः अपि अहं कार्तज्ञं विनिवेदयामि यत् ते सर्वेपि मह्यम् इमम् अवसरं प्रदत्तवन्तः येन अहम् अपि संस्कृतसेवायां रता भवेम। इदानीं वयं कक्षायाः प्रारम्भं कुर्मः। अहं पीपीटी इति शेर् करोमि। महोदय म्यूट् अस्ति। अस्तु, इदानीं दृश्यते वा मम विषयः? आम् महोदय। अस्तु आमाम्। अस्तु, अद्य अस्माकं यः विषयः वर्तते सः चतुर्थाध्यायः वर्तते। चतुर्थ अध्याये निर्णीताः विषयाः सन्ति, येषु प्रथमतया वर्तते क्षत्रिप्रत्ययान्तः। तत्र यद्यपि तृतीया विभक्तितः प्रारब्धा, किन्तु अहं यथा विभावयामि यत् क्षत्रिप्रत्ययान्तस्य प्रारम्भतः यदि वयं अध्ययनं कुर्मश्चेत् तर्हि अस्य अवगमनं सरलतया स्यात् इति। तर्हि क्षत्रिप्रत्ययः अस्य एकं सुभाषितं वर्तते अस्मिन्नेव, यथा भवन्तः द्रष्टुं शक्नुवन्ति, गच्छन् पिपीलिको याति योजनानां शतान्यपि अगच्छन् वैनतेयोऽपि पदम् एकं न गच्छति। अत्र गच्छन् आगच्छन् इति उभयत्रापि, अत्र गच्छन् आगच्छन् इति उभयत्रापि क्षत्रिप्रत्ययः अस्ति। तर्हि अस्य किमर्थः? यत् पिपीलिकः समकालमेव गच्छति। यदा पिपीलिकः गमनं करोति तर्हि गमनकाले सः योजनम् अपि गन्तुं शक्नोति, शतयोजनम् अपि गच्छति। किन्तु वैनतेयः अर्थात् गरुडः यः वर्तते, पक्षी अस्ति, सः न गच्छति चेत्, गमनं न करोति चेत् तर्हि एकं पदम् अपि न गच्छति। क्षम्यतां महोदय, स्लाइड द्वितीय स्लाइड अवै। किं?
स्लैड् मध्ये प्रथम स्लैड् दृश्यते। प्रथमेव दृश्यते। अस्तु, अहम् एकनिमिषम्। इदानीं दृश्यते वा? आम्, इदानीं दृश्यते। अस्तु, तर्हि अत्र भवन्तः द्रष्टुं शक्नुवन्ति अस्य सुभाषितस्य आशयः अयम् एव वर्तते यत् यदा कोऽपि गमनं कार्यं यदि वयं कार्यं कुर्मश्चेत् तर्हि कीदृशमपि कार्यं पर्वतसदृशमपि कार्यं वयं कर्तुं शक्नुमः। किन्तु यदि अकर्मण्यता स्यात्, यदि वयं कार्यम् एव न करिष्यामः तर्हि किमपि कार्यं वयं न करिष्यामः। अतः आकर्मण्यता अस्मासु कदापि न स्यात्। यदि कठिनम् अथवा बृहत् कार्यम् अपि वर्तते तर्हि अपि धैर्यं दधातु, धैर्यं निधाय कार्यं कुर्वन्तु, तर्हि बृहत् कार्यम् अपि भविष्यति। तावत्पर्यन्तं न भविष्यति, किन्तु किञ्चित् कार्यं किञ्चित् कृत्वा भवन्तः लक्ष्यं प्राप्तुं शक्नुवन्ति। यदि लक्ष्यं बृहदपि वर्तते नास्ति चिन्ता, अस्माभिः सदैव गमनीयम्। एतदेव अस्य श्लोकस्य, अस्य सुभाषितस्य आशयः वर्तते। अवगतं वा? अस्तु, इदानीं क्षत्रिप्रत्ययेषु वयम् आगच्छामः। क्षत्रिप्रत्यये यथा प्रथमा विभक्त्याम् अत्र क्षत्रि इत्यत्र अकारः अवशिष्यते, पुनः त इति अवशिष्यते। श त क्षत्रि इति वर्तते खलु। क्षत्रि श अ त्रि श अ तरि इति अस्ति। तत्र अ त इत्येव अवशिष्यते। षकारस्य लोपः भवति, यतोहि एकः नियमः वर्तते यत्र प्रत्ययस्य प्रारम्भः षकारेण स्यात्। यत्रापि प्रत्ययस्य प्रारम्भः षकारेण स्यात् तत्र षकारस्य लोपः भवति। यदि अन्ते स्वरः आगच्छति, सः स्वरः यदि अनुनासिकः भवति, अत्र क्षत्रि वस्तुतः क्षत्रि इति वर्तते, अतः ऋकारस्यापि लोपः भवति। तदनन्तरम् अत इत्येव अवशिष्यते। इदानीम् अर्थात् पठ धातुः यदि अस्ति चेत् तर्हि पठत् इत्येव रूपं भविष्यति। तर्हि प्रथमायां विभक्त्यां रूपम् अस्ति बालकः पठन् गच्छति, छात्रः शृण्वन् लिखति, ऋषिः उपविशन् जपति, नर्तकः नृत्यन् गायति, कपिः खादन् आरोहति, नेता स्मरन् लिखति इत्यत्र। अर्थात् कथं लिखति? पठन समकालं लिखति चेत् तर्हि लिखन् पठति, खादन समकालं पिबति चेत् तर्हि पिबन् खादति। अस्तु, इदानीं भवन्तः वदन्तु, भ्रमण समकालं खादति चेत् किं भविष्यति? पठन समकालं लिखति चेत् लिखन् पठति, खादन समकालं पिबति चेत् तर्हि पिबन् खादति, भ्रमण समकालं खादति तर्हि भ्रमण समकालं खादति किं भविष्यति?
अवगतं न वा? यद् अपि अहं प्रश्नं पृच्छामि तद् अवगम्यते न वा? यदि कृष्णः भ्रमणसमकालं खादति तर्हि कृष्णः खादन् भ्रमति। अवगतं न वा? पुनः राघवः श्रवणसमकालं पिबति, श्रवणसमकालं पिबति तर्हि किं भविष्यति रूपम्? वदन्तु। अब एक वाक्य है श्रवण समकालम पठति, इसको आप कैसे बोलेंगे? मेरी बात यदि आप लोग सुन रहे हो, श्रवण समकालम पठति तर्हि पठ धातोः क्षत्रिय रूपं किं भविष्यति? मम यद् अपि अहं कथयामि तत् अवगम्यते न वा? आम् आम् अवगम्यते महोदय। अस्तु। पठ धातोः क्षत्रि इति भवति, पठन् इति भवति। आम्, पठ धातोः क्षत्रि। तर्हि यदि अहं कथयामि भ्रमणसमकालं पठति तर्हि किं भविष्यति? भ्रमन् पठति पठन् अथवा भ्रमति। पठन् भ्रमति। अस्तु। श्रवणसमकालं गायति, श्रवणसमकालं गायति। पुनः उच्यताम्। आम्, गायन् शृणोति, गायन् शृणोति। अवगतं वा? पुनः पठनसमकालं गायति, पठनसमकालं गायति चेत् किं भविष्यति? पढ़ने के समय कोई गा रहा है तो ऐसे में क्या बोलेंगे? गायन पठति। किं वदिष्यामः? गायन पठति। किं भविष्यति? गायन पठति। अस्तु। इत्थम् अस्माभिः एतद् अवगतं यत् कथं कुत्र क्षत्रि प्रत्ययः योजनीयः। इदानीं वयं पठिष्यामः यत् अस्य रूपस्य प्रक्रिया का वर्तते। तर्हि अस्य रूपस्य प्रक्रिया वस्तुतः अत्र यथा मया पूर्वमेव उक्तं यत् क्षत्रि इत्यत्र अत एव अवशिष्यते। तथैव लिख धातोः यदि क्षत्रि प्रत्ययः भवति चेत् लिखत रूपं भवति। गम धातोः यदि क्षत्रि प्रत्ययः भवति चेत् यतोहि षकारः यत्रापि अस्ति तत्र षकारस्य इत्वात् गम अत्र सार्वधातुकत्वम् आयाति। सार्वधातुकत्वे गम धातोः गच्छादेशः भवति, पा धातोः पिब आदेशः भवति, घ्रा धातोः जिघ्र आदेशः भवति। तर्हि गच्छत्, पिबत् इत्यादिकं रूपं तत्र भवति। अवगतं वा? गम धातोः क्षत्रि प्रत्यये कृते सति गच्छत् रूपं भवति। पा धातोः क्षत्रि प्रत्यये कृते सति पिबत् रूपं भवति। अवगतं वा? इदानीं वयं पश्यामः यदि पठति पढ़ता है ऐसा कहना है तो पठन पढ़ता हुआ। लिखति लिखन समकालं तर्हि लिखन। वदति वयं प्रथम पुरुषे वदामः क्षत्रि प्रत्यये कृते वदन्। गायति इत्यस्य वदन्तु गायन् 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 एवं सत्यम्। इत्थमेव अस्य रूपं भविष्यति।
अस्तु, अहं पृच्छामि इदानीं क्रीड धातोः क्रीडति इत्यत्र क्रीडन् क्रीडन्, गच्छति इत्यत्र गच्छन् गच्छन्, सम्यक्। पुनः मिलति इत्यत्र मेलन् मिलन्, मेलन् नहीं मिलन्। अस्तु, इत्थम् अस्माभिः अधीतं यत् कथं प्रथमा विभक्त्यां कथं रूपं भवति। इदानीं कुत्रचित् विशेषः नियमः अपि भवति, यथा अत्र भवन्तः पश्यन्तु, यथा अस्माकं समक्षे शब्दः वर्तते श्रुधातुः, यथा श्रुधातुः वर्तते। श्रुधातोः शृण्वन् रूपं भवति। किमर्थमिति चेत् तत्र प्रथमपुरुषस्य अत्र शृणोति रूपं भवति। यत्र अति पठति, यदा पठति इति रूपं भवति चेत् तर्हि तत्र पठन् इति रूपं भविष्यति। किन्तु यत्र शृण्वन् अत्र शृणोति अति न भवति, तत् प्रथमपुरुषस्य एकवचने यत्र अति न भवति तत्र शृण्वन् इति रूपं भविष्यति। गृह्णाति अत्र गृह्णन् एव रूपं भविष्यति। अवगतं वा? क्रीणाति क्रीणन् रूपं भविष्यति। अवगतम्? कुत्रचित् इतोपि नियमः विशिष्टः वर्तते, यदा ददाति, ददाति इत्यस्य रूपं ददत्, पुनः दधाति इत्यस्य रूपं दधत्, बिभेति इत्यस्य रूपं बिभ्यत्, इत्थम् एव अत्र रूपं भवति। अवगतं वा? सन्देहः अस्ति चेत् भवन्तः प्रष्टुं शक्नुवन्ति। अत्र किं पुल्लिङ्गे ददन् इति रूपं न भविष्यति, धा धातोः दधन् रूपं न भविष्यति, बिभ्यन् रूपम् अशुद्धं वर्तते। अवगतं न वा? ददतेव शुद्धं वर्तते, दधतेव शुद्धं वर्तते, बिभ्यतेव शुद्धं वर्तते। इत्थं वयं सर्वेपि एकवचने कथं रूपं भवति इति अस्माभिः अधीतम्। इदानीं वयम् आगच्छामः द्विवचनेषु बहुवचनेषु कथं रूपं भवति चेत्, तर्हि पठन् पठन्तौ पठन्तः, गमधातोः गच्छन् गच्छन्तौ गच्छन्तः, लिख धातोः लिखन् लिखन्तौ लिखन्तः, किं भवन्तः वदन्तु? दा धातोः मया आम् ददत् ददतौ ददतः, यत् भवन्तः अपि वदन्तु। एतदर्थमेव मया निर्मितं यत् भवन्तः अत्र द्रक्ष्यन्ति, अत्र भवन्तः पठिष्यन्ति। अस्तु अस्तु, पुनः वयम् आगच्छामः स्त्रीलिङ्गे। स्त्रीलिङ्गे यथा भवन्तः अत्र द्रष्टुं शक्नुवन्ति, एका नटी वर्तते, सा नृत्यति, तत्र सा गायनम् अपि करोति। सा गायनं करोति, अतः अत्र वयं वक्तुं शक्नुमः यत् नटी गायन्ती नृत्यति, सा गायनमपि करोति नृत्यति च। राधा हसन्ती मालां रचयति, राधा मालां रचयति, तत्र सा हसनमपि करोति, तर्हि राधा हसन्ती मालां रचयति, इत्थं रूपम् अत्र भविष्यति। अत्रापि क्वचित् विशेषः नियमः अपि वर्तते, यथा ज्ञाधातोः जानति, सर्वत्र एव गायन्ति इति रूपं, पठ धातोः पठन्ति, पुनः खाद धातोः खादन्ति, पुनः जप धातोः
जपन्ति दृश् धातोः भवन्तः अपि वदन्तु दृश् धातोः किं रूपं भविष्यति दृश् धातु से क्या रूप होगा आप लोग बताएं दृश् धातु से क्या रूप होगा पश्यन्ति पश्यन्ति सत्यं दृश् धातोः पश्यन्ति खाद धातोः खादन्ति खादन्ति सत्यम् एवमेव रूपं भविष्यति तर्हि तत्रैव ज्ञा धातोः जानन्ति रूपं न भविष्यति ज्ञा धातोः जानति इति रूपं भविष्यति क्री धातोः कुर्वति श्रु धातोः शृण्वति क्री धातोः क्रीणति क्रयणार्थे वर्तते एतत् अस्तु अवगतं वा यदि अस्य ज्ञानं न स्यात् तर्हि तृतीयायां विभक्त्यां भवन्तः प्रवेष्टुं न शक्नुवन्ति अतः एव मया इतः प्रारब्धम् अस्तु इदानीं वयम् आगच्छामः अस्य रूपेषु यथा पठन्ति भवन्तः वदन्तु अग्रे किं वर्तते पठन्ति अग्रे मन्येऽहं यत् भवन्तः सर्वेपि अन्यत्र व्यस्ताः सन्ति भवन्तः सर्वेपि स्वचित्रम् उद्घाटयन्तु येन भवतां मनः अत्र भविष्यति अवगतं न वा इदानीं भवन्तः अत्र दृश्यते न वा महोदय प्रायशः सर्वेषाम् अनुमतिः नास्ति अत्र किम् वीडियो ऑडियो ऑन न भवति सर्वेषाम् अस्तु अनुमतिः नास्ति अस्तु तर्हि अत्र भवन्तः एतत् दृश्यते वा एतत् पठन्तु किं लिखितं वर्तते रूपं पठतु पठन्ति अग्रे स्क्रीन् न दृश्यते महोदय पठन्ति पठन्त्यो पठत्यः दृश्यते न वा स्क्रीन् दृश्यते सम्यक् दृश्यते अस्तु अस्तु तर्हि अग्रे वदन्तु वद धातोः वदन्तु वदन्ति वदन्त्यौ वदन्त्यः भ्रम धातोः किम् एवमेव यथा पठन्ति इति वर्तते तथैव वदन्तु भ्रमन्ति भ्रमन्ति भ्रमन्त्यो भ्रमन्त्यः शोभनं स्मृ धातोः स्मरन्ति स्मरन्ति स्मरन्त्यो स्मरन्त्यः शोभनं गायन्ति गायन्त्यौ गायन्त्यः अवगतं न वा अस्तु इदानीं वयम् आगच्छामः नपुंसकलिङ्गे अत्र भवन्तः पश्यन्तु अत्र यानम् अस्ति यानं किं करोति गच्छद् अस्ति यानम् अस्ति नपुंसकलिङ्गम् अतः गमधातोः शत्री प्रत्यये कृते तस्यापि नपुंसकलिङ्गम् एव जातम् इदानीं यानं गच्छद् अस्ति अत्र जलम् अस्ति जलं वहद् अस्ति तर्हि अस्य रूपं कथं भविष्यति चलत् चलति चलन्ति चलत् चलति चलन्ति विकसत् विकसति विकसन्ति
अवगतं? भवन्तः पठन्तु। चल धातोः वदन्तु। चल धातोः रूपं नपुंसकलिङ्गे। आम्, विकसत् रूपं। आम्, पठ धातोः रूपं विकसन्ति। पठ धातोः पठति। आम्, चलत्। अस्तु, भवत्। भवत् भवति भवन्ति आम्, पुनः शृण्वत्। शृण्वत्। शृण्वत् शृण्वति इति। शृण्वन्ति। जनयत्। गच्छत्। गच्छत् गच्छति गच्छन्ति। इत्थं प्रथमायां विभक्त्याम् अस्य रूपं भवति। अवगतं वा? प्रथमा विभक्तिः अवगता? इदानीं वयम् आगच्छामः द्वितीयायां विभक्त्यां प्रविशामः। द्वितीया विभक्त्यां किं वर्तते? यत् रमेशः पठति, सुरेशः तं पश्यति। अत्र द्वे क्रिये भवतः पठनमपि भवति, दर्शनमपि भवति। तर्हि वयम् एतद् एकं कृत्वा वक्तुं शक्नुमः। सुरेशः पठन्तं रमेशं पश्यति। स्त्रीलिङ्गे पश्यन्तु। लता गच्छति, माला ताम् अनुसरति। अत्र पुनः एकीकृत्य वयं वक्तुं शक्नुमः। माला गच्छन्तीं लताम् अनुसरति। पुनः यानं गच्छति, रामः यानम् आरोहति। अत्र रामः गच्छति, यानम् आरोहति। इत्थं रूपं भवति। अवगतं वा? इदानीम् अहं पुनः पृच्छामि। चोरः धावति। चोर दौड़ता है। चोरः धावति। आरक्षकः तं अनुधावति। आरक्षक उसके पीछे दौड़ता है। अब इसको द्वितीय विभक्ति में परिवर्तन करके बताइए। चोरः धावति, आरक्षकः अनुधावति। तर्हि आरक्षकः धावन्तं चोरम् अनुधावति। इत्थं भविष्यति। अवगतं न वा? इदानीं वयम् अस्य विभक्त्यां रूपाणि पश्यामः। पठन्तं, पठन्तौ, पठतः, पठन्तीं, ये पुल्लिङ्गे। स्त्रीलिङ्गे भवति पठन्तीं, पठन्त्यौ, पठन्तीः। यदि ज्ञा धातु वर्तते चेत् तर्हि जानतीं, जानत्यौ, जानतीः। शृण्वतीं, शृण्वत्यौ, शृण्वतीः। इत्थमेव रूपं भविष्यति। पुनः नपुंसकलिङ्गे पठत्, पठति, पठन्ति। इत्थं रूपं भविष्यति। अवगतं न वा? नपुंसकलिङ्गे। इदानीं वयम् आगच्छामः अस्माकं पाठ्यक्रमे। पाठ्यक्रमे निर्धारितः वर्तते। तृतीया विभक्तिः निर्धारिता अस्ति। वयम् आगच्छामः तृतीयायां विभक्त्यां। तृतीया विभक्त्यां रूपं कथं भवति? अत्र भवन्तः पश्यन्तु। रूपं पठत्। भवन्तः वदन्तु किं रूपमस्ति? रूपं वदतु, उच्चारयन्तु। पठता। वदन्तु मम पृष्ठतः। पठता, पठद्भ्यां, पठद्भिः,
पुनः स्त्रीलिंगे पठन्त्या पठन्त्या पठन्त्यां पठन्तीभिः वदतु। आम् नपुंसकलिङ्गे वदतु। पठन्तीभ्यां पठन्तीभिः आम् नपुंसकलिङ्गे वदतु पठता पठद्भ्यां पठद्भिः। पठता पठद्भ्यां पठद्भिः आम् सम्यक्। अस्तु अहम् इदानीं भवतः यः अस्माकं यः निर्धारितः पाठः वर्तते तत्र वयं पश्यामः। इदानीं भवन्तः सर्वेपि यत्र तृतीया विभक्तिः वर्तते तं कथयन्तु। सन्मार्गे गच्छता भवता सर्वं साध्यते। अत्र कुत्र वर्तते क्षत्री प्रत्ययः? वदतु। सन्मार्गे गच्छता भवता सर्वं साध्यते। अत्र कुत्र वर्तते क्षत्री प्रत्ययः? कस्मात् धातोः अस्ति? वदन्तु। गम धातुः। गम धातोः क्षत्री प्रत्ययः वर्तते। अर्थात सन्मार्ग में जाते हुए आप सब कुछ साध्य कर सकते हैं। आपके द्वारा यदि सन्मार्ग पर चला जाएगा तो सब कुछ साधित हो जाएगा एवं उक्तम् अस्ति। अस्तु पुनः वयम् अग्रे पठामः। अग्रे वाक्यं वदतु। वदन्तु द्वितीयं वाक्यं किं वर्तते? धर्मं त्यजता त्वया किम् अर्जितम्? धर्मं त्यजता त्वया किम् अर्जितम्? अत्र कुत्र वर्तते क्षत्री प्रत्ययः? वदन्तु। यच् धातुः। त्यज धातोः वर्तते। तर्हि त्यजता इति रूपम्। धर्म को यदि त्याग दिया तो आपने क्या पाया? धर्म को त्यागते हुए आपने क्या अर्जन किया? ये अर्थ होगा इसका। पुनः जाति पुष्पं जिघ्रता तेन आनंदः अनुभूतः। एकः पुष्पं वर्तते, पुष्पस्य जातिः वर्तते, जाति पुष्पं तं जिघ्रता। अत्र जिघ्रता इत्यत्र क्षत्री प्रत्ययः वर्तते। तर्हि घ्रा धातोः यदि क्षत्री प्रत्ययः भवति तर्हि जिघ्रता इति रूपं भवति। तेन आनन्दः अनुभूतः। अवगतं वा? गर्जता व्याघ्रेण इतस्ततः परिभ्रान्तम्। अत्र कुत्र वर्तते क्षत्री प्रत्ययः? गर्ज धातोः क्षत्री प्रत्ययः। व्याघ्रः गर्जयति इतस्ततः परिभ्रमति। तर्हि गर्जता व्याघ्रेण इतस्ततः परिभ्रान्तम्। अत्र त प्रत्ययः वर्तते। यह प्रत्ययः कर्मणि वर्तते। अतः एव क्षत्री प्रत्यये कर्तरि अपि तृतीया विभक्तिः वर्तते। अवगतं वा? ये जो गर्जता व्याघ्र है ये तृतीया विभक्ति का प्रयोग किया गया है। गर्जता व्याघ्रेण इसको क्यों किया गया है? क्योंकि यहाँ पे त प्रत्यय का प्रयोग किया गया है। परिभ्रांतम यहाँ पे जब भी त प्रत्यय का प्रयोग किया जाएगा तो वह प्रायः कर्मवाच्य में होगा। कर्मवाच्य में होगा तो आपको कर्ता में तृतीया विभक्ति करनी होगी। ठीक है। अगला है प्रतिदिनं भगवद गीतां पठता छात्रेण श्लोकाः कंठस्थीकृताः। यहाँ पे बताइए कहाँ क्षत्री प्रत्यय है? बताएं।
बताइए कहाँ है क्षत्रिय प्रत्यय? पठता। तो यहाँ, हाँ पठता, यहाँ पे क्षत्रिय प्रत्यय किया गया है। ठीक है, अब हम चलते हैं इसके बहुवचन पे, थोड़े से उदाहरण देख लेते हैं। जैसे इन्होंने कहा क्रीडद्भिः बालैः महान कोलाहलः कृतः, अर्थात खेल रहे बच्चे बहुत कोलाहल कर रहे हैं, बच्चों के द्वारा बहुत कोलाहल किया गया। यहाँ पे एक त प्रत्यय है और तृतीया विभक्ति कर्ता में की गई है। तो क्रीडद्भिः, क्रीडद्भिः में क्षत्रिय प्रत्यय का प्रयोग किया गया है। अस्तु अवगतं वा? निन्दद्भिः जनैः अन्यस्य दोषाः न एव अवलोक्यन्ते। ये कितना अच्छा वाक्य है। जो निंदा कर रहे लोग होते हैं वह हमेशा दूसरे का दोष ही देखते हैं। तो यहाँ पर भी निन्दद्भिः में हमने क्षत्रिय प्रत्यय किया है। ठीक है, तो इस प्रकार से आपने देखा कि तृतीया विभक्ति के प्रयोग को आप देख चुके होंगे। अत्रापि मया अपि अत्र लिखितं वर्तते, लिखन् छात्रः अल्पाहारं खादति। अत्र लिखता छात्रेण अल्पाहारः खाद्यते इत्थं रूपाणि अत्र भवितुम् अर्हति। अवगतं न वा? इस प्रकार से रूप होगा। तो थोड़ा सा हम इस पर एक अभ्यास कर लें क्या? छात्रः, छात्रेण ग्रन्थः किं, पुनः अहं वदामि। अत्र लिखता छात्रेण अल्पाहारः खाद्यते, इसका आप लोग द्विवचन में रूप बनाइए। द्विवचन में रूप बनाएं। लिखता का द्विवचन क्या होगा? आपके सामने मैं तृतीय विभक्ति लेकर आ रही हूं। देखिए, लिखता का द्विवचन क्या होगा बताइए? क्या होगा बताइए? हाँ, तो लिखद्भ्याम हो जाएगा। ठीक है ना? तो लिखद्भ्याम, आगे बताइए। ये आपके पास उदाहरण है। छात्रेण का द्विवचन बनाइए। छात्राभ्याम। छात्राभ्याम, तो लिखद्भ्याम छात्राभ्याम किं खाद्यते? छात्राभ्याम अल्पाहारः खाद्यते। अल्पाहारः खाद्यते। अस्तु, अस्यैव बहुवचनमपि करोतु। अहं पुनः दर्शयामि, क्षम्यताम्, अत्र दर्शयामि, करोतु। लिखद्भिः छात्रैः। हाँ, छात्र इत्यत्र किं भविष्यति? छात्रैः। हाँ, छात्रैः अल्पाहारः खाद्यते। आम्, सम्यक्। अस्तु, पुनः द्वितीयं वाक्यं वर्तते। गायन्ती नटी नृत्यति इत्यस्य कर्मवाच्ये गायन्त्या नट्या नृत्यते, अस्य द्विवचनं करोतु। गायन्त्या इति एकवचनं, द्विवचनं करोतु। गायन्ती, गायन्त्या इत्यस्य किं भविष्यति? गायन्तीभ्यां। गायन्तीभ्यां, सम्यक्, शोभनं। गायन्तीभ्यां, पुनः नटी इत्यस्य? नटीभ्यां। नटीभ्याम्, आं, नृत्यते, शोभनं। पुनः अस्य बहुवचनं करोतु। गायन्ती इत्यस्य बहुवचने किं वर्तते? गायन्तीभिः। गायन्तीभिः, पुनः नटी इत्यस्य? कथयतु। नटी इत्यस्य भिस् करोतु, भिस्। नटीभिः। अत्र नटी इत्यत्र भी भिस् संयोजयतु, किं भविष्यति? यहाँ पे भी लगा दीजिए केवल। क्या होगा नटी के आगे? नटीभिः। गायन्तीभिः नटीभिः, और यहाँ पर नृत्यते। हो गया? अस्तु, बहुवचने वयम् आगच्छामः। बहुवचने गच्छत् यानं
शब्दं करोति। तृतीया विभक्त्यां किं भवति? वदतु, उच्चारयन्तु। ये वाक्य को आप लोग बोल दीजिए। ये जो वाक्य लिखा है बोलिए। किम अस्ति वाक्यम? गच्छता यानेन शब्दः गच्छता यानेन शब्दः क्रियते। अस्तु, अस्य इदानीं द्विवचनं कुर्वन्तु। गच्छता इत्यस्य द्विवचनं किं भविष्यति? अत्र भवन्तः पश्यन्तु, कुर्वन्तु। गच्छन्तिभ्यां गच्छद्भ्यां, गच्छद्भ्यां गच्छद्भ्यां। पुनः यान इत्यस्य वदतु। यानाभ्यां किं भविष्यति? यानाभ्यां यानाभ्यां शब्दः क्रियते। इदानीं बहुवचने कुर्वन्तु। गच्छदा इति वर्तते, अत्र किम्? एतत् अनेन कुर्वन्तु। बहुवचने किं भविष्यति? वदन्तु। गच्छद्भिः अत्र यानभिः एवं। शब्दं गच्छद्भिः मुखे एव वदन्ति, अत्र वैखर्यामपि वदन्तु। मम श्रवणे न आगच्छति। वदन्तु। यानभिः शब्दं करोति। गच्छद्भिः। स्खलनं स्यात् नास्ति चिन्ता, किन्तु वदन्तु। मया पूर्वमेव सुभाषितम् उक्तं यद् यदि गच्छति गच्छन् पिपीलिकः, यदि भवन्तः वदिष्यन्ति चेत् तर्हि सर्वमपि शुद्धं वदिष्यन्ति। यदि अवदन्तः स्युः तर्हि तत्र किमपि न कर्तुं शक्नुवन्ति। अवगतं न वा? वाणी एकदा एव न आगच्छति, वदन् वदन् एव आगच्छति। अवगतं वा? अतः वदन्तु। स्खलनं स्यात् नास्ति चिन्ता। स्खलनं स्यात् तस्य शुद्धीकरणं भविष्यति, शुद्धता भविष्यति। तर्हि बहुवचने कथयन्तु। किं भविष्यति? गच्छति इत्यस्य वदन्तु। गच्छद्भिः। सत्यं, गच्छद्भिः। पुनः यान इत्यस्य बहुवचनं किं? यानैः। किं? शब्दः क्रियते। गच्छद्भिः यानैः शब्दः क्रियते। अवगतं वा? अस्तु, इदानीं वयम् आगच्छामः चतुर्थ्यां विभक्त्याम्। अत्र भवन्तः पश्यन्तु। बालकः लिखति, माता तस्मै दुग्धं ददाति। बालकः लिखति, माता तस्मै दुग्धं ददाति। तर्हि अत्र माता लिखते, अत्र अस्ति शत्री प्रत्ययः। लिखते इत्यत्र वर्तते शत्री प्रत्ययः। अवगतं न वा? अत्र अस्ति शत्री प्रत्ययः लिखते इत्यत्र। माता लिखते बालकाय दुग्धं ददाति। अग्रे भवन्तः पश्यन्तु। भगिनी क्रन्दति, भ्राता तस्यै वस्त्रं ददाति। अत्र या क्रन्दति इत्यत्र शत्री प्रत्ययः कृतः। क्रन्दन्त्यै, भ्राता क्रन्दन्त्यै भगिन्यै वस्त्रं ददाति। अवगतं न वा? स्त्रीलिङ्गे। पुनः वृक्षात् आम्रं पतति, बालकाः तस्मै धावन्ति। अत्र बालकाः पतते। पत धातोः शत्री प्रत्ययः कृतः। पतते आम्राय धावन्ति। अत्र चतुर्थ्यां विभक्त्यां किं रूपं भवति इति अत्र लिखितं वर्तते। पठते, पठद्भ्यां, पठद्भ्यः। पठन्त्यै, पठन्तीभ्यां, पठन्तीभ्यः। अवगतं न वा?
अस्तु, अवगतं वा? पुनः आं महोदय। पुनः नपुंसकलिङ्गे अपि इत्थम् एव रूपं भविष्यति, यद् रूपं पुल्लिङ्गे अस्ति। तर्हि आम्, पठते, पठद्भ्यां, पठद्भ्यः। तर्हि वयम् इदानीं पश्यामः। माता लिखते बालकाय दुग्धं ददाति, अस्य द्विवचनं कुर्वन्तु। माता इत्यस्य माता एव, लिखते इत्यस्य द्विवचनं करोतु। द्विवचने किं भविष्यति? लिखितं। लिखद्भ्यां किं भविष्यति? वदतु। लिखद्भ्यां वदतु। क्षम्यतां, हां, लिखद्भ्यां। तर्हि लिखद्भ्यां, माता लिखद्भ्यां। बालक इत्यत्र किं भविष्यति द्विवचने? वदन्तु। बालकाभ्यां किं भविष्यति? वदन्तु। बालकाभ्याम्। आं, बालकाभ्यां। तर्हि माता लिखद्भ्यां बालकाभ्यां दुग्धम्, अत्र किं भविष्यति? ददाति इत्यत्र किमपि अन्यत् अपि भविष्यति न वा? ददाति भविष्यति। किम्? अत्र ददाति एव भविष्यति। किमर्थं ददाति भविष्यति? यतोहि कर्ता एकवचनमस्ति, माता। माता इत्यत्र एकवचनं वर्तते, अतः ददाति इत्यत्रापि एकवचनमेव भविष्यति। अवगतं न वा? इदानीं वयं पश्यामः द्विवचने। द्विवचने वर्तते भ्राता क्रन्दन्त्यै भगिन्यै वस्त्रं ददाति। अत्र द्विवचने करोतु। भ्राता इत्यस्य भ्राता एव करोतु। क्षत्री प्रत्ययान्तः यः वर्तते तत्र द्विवचनं। क्रन्दन्त्यै, अत्र द्विवचने किं भविष्यति? क्रन्दन्त्यै, अत्र द्विवचने किं भविष्यति? क्रन्दन्तीभ्याम्। क्रन्दन्तीभ्याम्। अस्तु, तर्हि भ्राता क्रन्दन्तीभ्यां, पुनः भगिनीभ्यां वस्त्रं ददाति। ठीक है भाई, दो रोती हुई बहनों को वस्त्र देता है। इदानीं पुनः अत्र पुनः पश्यामः। पुनः भ्राता, भ्राता अत्र बहुवचने किं भवति? वदन्तु, किमस्ति? पठतिभ्यः। क्रन्दन्तीभ्यः। भ्राता क्रन्दन्तीभ्यः। पुनः भगिनी इत्यत्रापि चतुर्थी विभक्तिं करोतु, बहुवचनं करोतु। भगिनीभ्यः वस्त्रं ददाति। अवगतं वा? अस्तु, इदानीं वयं नपुंसकलिङ्गे पश्यामः। वृक्षात् आम्रं पतति। वृक्ष से आम गिरता है। बालकाः तस्मै धावन्ति। बालक उसके लिए दौड़ते हैं, बच्चे उसके लिए दौड़ते हैं। तो अत्र बालकाः पतते आम्राय धावन्ति। बालक गिरते हुए आम के लिए दौड़ते हैं, ऐसा हो जाएगा। अब इदानीं अस्य द्विवचने करोतु। किं? क्षम्यताम्, अत्र बहुवचने अस्ति, एकवचने करोतु। बालकाः इत्यस्य एकवचनं करोतु। बालकाः एकवचने किं? बालकः। अवगतं? पुनः पतते वर्तते, अस्य द्विवचनं करोतु।
क्षम्यताम्, अत्र यः क्षत्रियप्रत्ययान्तः वर्तते तस्यैव द्विवचनं करोतु। पतते, पतते अस्य द्विवचनं पतद्भ्यां। पतद्भ्यां। कस्मै, किसके लिए दौड़ रहा था वो? आम के लिए ना। तो आम के लिए क्या हो जाएगा? आम्र में भी द्विवचन लगा दीजिए। आम्रभ्याम्। आम्राभ्यां धावन्ति। अस्तु, इदानीं बहुवचने अपि करोतु। बालकाः, पुनः पतत् शब्द है, तो यहाँ पे बहुवचन में क्या हो जाएगा? पतद्भ्यः। पतद्भ्यः। आम्रभ्यः। पतद्भ्यः। आम्र का क्या होगा? आम्रभ्यः। आम्रेभ्यः धावन्ति। अवगतं वा? तो इत्थम् अस्माकं चतुर्थी विभक्ति अपि सम्पन्ना। कानिचित् उदाहरणानि वर्तन्ते, वयम् एकं वारं पश्यामः। धावते बालकाय लेखनीं देहि। अत्र पुल्लिङ्गे धावते बालकाय अत्र चतुर्थी विभक्त्याः प्रयोगः कृतः। पक्षपातं कुर्वते तस्मै एषा कुप्यति। अत्र कुत्र वर्तते चतुर्थी विभक्ति? क्षत्रिय प्रत्ययान्तः कुर्वते इत्यत्र। पठद्भ्यः छात्रेभ्यः अलसाः असूयन्ति। अत्र कुत्र वर्तते चतुर्थी विभक्ति? पुनः क्षत्रिय प्रत्ययः। वदन्तु। पठद्भ्यः, आपके पास आपकी वो पुस्तक होगी, देखिए उसमें क्या लिखा हुआ है। पठद्भ्यः छात्रेभ्यः अलसाः असूयन्ति। आप सब में कौन कौन है पठद्भ्यः छात्रेभ्यः और कौन कौन है अलसाः? असूया न स्यात्। सर्वेपि वदन्तु। सर्वेपि पठद्भ्यः छात्रेभ्यः एव स्युः। अस्तु, तर्हि अत्र पठधातोः क्षत्रिय प्रत्ययान्ते बहुवचने रूपम् अस्ति पठद्भ्यः छात्रेभ्यः। अस्तु, क्रीडद्भ्यः बालकेभ्यः पाठः न रोचते। अत्र चतुर्थी विभक्तिः वर्तते बहुवचने क्रीडद्भ्यः, अत्र क्षत्रिय प्रत्ययः वर्तते। अवगतं वा? इत्थम् अस्माभिः पठितं चतुर्थी विभक्तिः, पठिता चतुर्थी विभक्तिः। वयम् आगच्छामः पञ्चम्यां विभक्त्यां। पञ्चम्यां विभक्त्यां किं भवति? पुल्लिङ्गे भवति पठतः, पठद्भ्यां, पठद्भ्यः। भवन्तः अपि वदन्तु, उच्चारणं करिष्यन्ति चेत् तर्हि एव अभ्यासः भविष्यति। क्या है पंचमी विभक्ति? पढ़िए थोड़ा। क्या है रूप? पठतः, पठद्भ्यां, पठद्भ्यः। पठद्भिः, पठद्भ्यः। अस्तु, तर्हि लिख धातोः किं रूपं भवति? लिखतः, लिखद्भ्यां, लिखद्भ्यः। शोभनं। गम धातोः कथं रूपं भविष्यति? गच्छतः, गच्छतभ्यां, गच्छद्भ्यः। आम्, शोभनम्। अस्तु, स्त्रीलिङ्गे कथं रूपम् अस्ति? पठन्त्याः, पठन्तीभ्यां, पठन्तीभ्यः। कथं रूपं वर्तते? इदानीं वदतु। पठन्त्याः, पठन्त्याः, पठन्तीभ्यां, पठन्तीभ्यः। अस्तु, अर्चन्ति इत्यस्य कथं? अर्चन्त्या, अर्चन्तीभ्यां, अर्चन्तीभ्यः। अस्तु, पचन्ति इत्यस्य? पचन्ति, पाकं करोति। पचन्त्या, पचन्तीभ्यां, पचन्तीभ्यः। पश्यन्ति इत्यस्य कथं रूपं? पश्यन्त्या, पश्यन्तीभ्यां, पश्यन्तीभ्यः। अस्तु, पुनः भ्रमन्ति इत्यस्य रूपं? भ्रमन्त्या, भ्रमन्तीभ्यां, भ्रमन्तीभ्यः। इत्थमेव अस्य रूपं भविष्यति। अवगतं? तर्हि इदानीं वयं पश्यामः, अत्र
वाक्यं वर्तते सैनिकः धावतः अश्वात् पतति। सैनिक दौड़ते हुए घोड़े से गिरता है। अत्र धावतः अत्र क्षत्री प्रत्ययः वर्तते। अवगतं वा? अस्य द्विवचनं करोतु। सैनिकः धावत् इत्यस्य द्विवचनं किं भविष्यति? वदतु। धावद्भ्यां पुनः कस्मात् पतति? कस्मात् पतति? अश्वाभ्याम् अश्वात् पतति। तर्हि अश्व इत्यस्य द्विवचने अश्वाभ्याम् अश्वाभ्याम् इदानीं पतति। अस्तु, बहुवचने कुर्वन्तु। सैनिकाः, अत्र सैनिकाः कुर्वन्तु। सैनिकाः पुनः सैनिकः अत्र धावद्भ्यः धावद्भ्यः शोभनं। पुनः अश्व इत्यस्य अश्वेभ्यः अश्वेभ्यः पुनः पतति अथवा पतन्ति। सैनिकः अस्ति चेत् तर्हि पतन्ति। अवगतं वा? इदानीं वयं पश्यामः स्त्रीलिङ्गे व्याघ्री गर्जति। शेरनी, व्याघ्री अर्थात शेरनी, शेरनी गर्जना करती है। तस्याः, उससे बालिका डरती है। तो बालिकाः गर्जन्त्या, क्षम्यताम्, अत्र बालिका भविष्यति। बालिका गर्जन्त्याः व्याघ्र्याः बिभेति। बालिका गर्जना करती हुई शेरनी से डरती है। अब इसका द्विवचन में रूप बनाइए। बालिका का बोलिए। बालिका गर्जन्ति बालिका का क्या हो जाएगा? बालिके। क्या होगा? बोलिए। बालिके गर्जन्तिभ्यां व्याघ्र बालिका एव करोतु, नास्ति चिन्ता। गर्जन्तिभ्यां पुनः बालिका गर्जन्तिभ्यां व्याघ्रभ्यां बिभेति। व्याघ्री, अत्र व्याघ्री शब्दः वर्तते। यथा गर्जन्ति शब्दः वर्तते तथैव व्याघ्री अपि शब्दः वर्तते। तर्हि व्याघ्रीभ्यां किं भविष्यति? व्याघ्रीभ्यां बिभेति। बिभेति। अस्तु, पुनः बहुवचने करोतु। बालिका गर्जन्तिभ्यः व्याघ्रीभ्यः बिभेति। बिभेति, शोभनम्। इदानीम् अत्र नपुंसकलिङ्गमपि वर्तते। नपुंसकलिङ्गे रूपं यथा पुल्लिङ्गे अस्ति तथैव प्रचलति। अवगतं वा? इदानीं पुष्पं विकसति, तस्मात् भ्रमरः मधु पिबति। पुष्प विकसित होता है और उस पुष्प से भ्रमर जो है वह शहद पीता है। तो अत्र किं भविष्यति? भ्रमरः विकसतः पुष्पात् मधु पिबति। भ्रमर, भंवरा विकसित होते हुए पुष्प से मधु पीता है। अब इसका आप द्विवचन बनाएंगे। बनाइए। भ्रमरः विकसद्भ्यां पुष्पाभ्यां मधु पीबति। शोभनम, बहुत बढ़िया। इसके बाद बहुवचन में बनाइए। भ्रमरः विकसद्भ्यः पुष्पेभ्यः मधु पीबति। शोभनम, बहु शोभनम, शोभनम। अस्तु, इदानीं वयं पश्यामः षष्ठी विभक्तिः। षष्ठी विभक्त्यां रूपं भवति। पठ धातोः रूपं कथं वर्तते? वदतु। वाचनं कुर्वन्तु। पठतः, पठताम्। आम्, शोभनम्। तर्हि लिख धातोः रूपं कथं भविष्यति? लिखतः, लिखतोः, लिखताम्। आम्,
गम धातो गच्छ धातोः रूपं कथं भविष्यति? गच्छत् इत्यस्य रूपं गच्छतः गच्छतु गच्छतु आम्। पा धातोः पिब धातोः पिबतः पिबतः पिबतु पिबतौ पिबताम् पिबताम् चलत् इत्यस्य चलतः चलता वदन्तु। चलतुः चलताम् आम् शोभनं। तर्हि वयम् इदानीं पुल्लिङ्गे पश्यामः। एतत् पठतः बालकस्य पुस्तकम्। बालकः अस्ति पुल्लिङ्गः, तत्रैव पठतः इति वर्तते। इदानीं द्विवचने रूपं वदन्तु। पठतुः आम् पठतोः अस्य बालकयोः बालकयोः पुस्तकं। शोभनं। पुनः बहुवचने रूपं करोतु। पठताम् एतत् पठता बालकानां पुस्तकम् कानां शोभनं शोभनम्। इदानीम् षष्ठीविभक्त्यां पुल्लिङ्गे कथं रूपम् अस्ति अस्माभिः दृष्टम्। इदानीं वयम् आगच्छामः स्त्रीलिङ्गे कथं रूपं भवति। तर्हि पठन्ति इत्यस्य पठन्त्याः, पठन्त्योः, पठन्तीषु वाचनं कुर्वन्तु। पठन्त्याः पठन्त्याः वदन्तु। पठन्त्योः पठन्तीषु आम् क्षम्यतां क्षम्यतां, पठन्तीषु इति न भविष्यति, पठन्तीनां पठन्तीनाम् इति रूपं भविष्यति। अस्तु इदानीं पदधातोः रूपं वदन्तु। पत् धातु पतन्ति इत्यस्य पतन्त्याः पतन्त्योः पतन्तिनः गायन्ति गायन्त्याः गायन्त्यो गायन्तिनः आं शोभनं। पिबन्ति पिबन्त्याः पिबन्त्यो पिबन्तीनाम् आं शोभनं। नयन्ति नयन्त्याः नयन्त्यो नयन्त्यनः नयन्तीनाम्। अस्तु इदानीं वयम् अत्र पश्यामः यत् क्षम्यताम् अत्र स्त्रीलिङ्गे वर्तते। एषः क्रीडन्त्याः बालिकायाः कन्दुकः। ये खेलती हुई बालिका का बॉल है। पुनः अस्य द्विवचनं कुर्वन्तु। द्विवचने किम्? एषः क्रीडन्त्योः बालिकयोः कन्दुकः आं शोभनम्। इदानीं बहुवचने करोतु। एषः क्रीडन्तीनां बालिकानां कन्दुकः आं शोभनम्। इदानीं नपुंसकलिङ्गे पुनः पश्यामः। नपुंसकलिङ्गे यद् अपि पुल्लिङ्गे भवति तदेव भवति। तर्हि किं भविष्यति वदन्तु। वदन्तु। पठतः बोलिए क्या होगा। पठतः नपुंसकलिङ्गे वदतु। पठतः पठतः पठतोः पठताम् आं सम्यक्। तर्हि इदानीं क्षम्यताम्। एतत् गच्छतः वाहनस्य चक्रम्। इदानीम् अस्य द्विवचनं करोतु।
द्विवचनम् एतत् एतत् गच्छनयोः गच्छतोः वाहनयोः चक्रम् आम् चक्रम् बहुवचने कुर्वन्तु एतत् गच्छतां वाहनानां चक्रम् सम्यक् शोभनम् इत्थम् अस्माभिः षष्ठी विभक्तिः अपि अधीता इदानीं सप्तम्यां विभक्त्यां वयं पश्यामः रूपं भवति वदन्तु पठति पठतोः पठत्सु किं रूपमस्ति वदन्तु पठति पठतोः पठत्सु पुल्लिङ्गे अस्तु इदानीं तरति तरति इत्यस्य रूपं श्रावयन्तु तरति तरतोः तरत्सु शोभनं गायत् इत्यस्य रूपं श्रावयन्तु गायति गायतो गायत्सु शोभनं क्रीडत् इत्यस्य रूपं श्रावयन्तु क्रीडति क्रीडतो क्रीडत्सु आम् अस्तु पुनः लिखत् इति रूपं श्रावयन्तु लिखति लिखतो लिखति लिखत्सु आम् तर्हि इदानीं वयं पश्यामः अस्य रूपम् अत्र चलति रथे यात्रिकः उपविष्टः अस्ति अत्र चलति रथे अत्र षत्री प्रत्ययान्तः वर्तते इदानीं द्विवचने अस्य रूपं श्रावयन्तु चलति रथे अस्य द्विवचनं करोतु किं चलतोः रूपमस्ति चलतोः रथयोः हाँ यात्रिकः उपविष्टः अस्ति अस्तु इदानीं बहुवचनं करोतु चलत्सु रथेषु यात्रिकः चलत्सु चलतेषु नहीं चलत्सु चलत्सु अस्तु तर्हि वदतु चलत्सु चलत्सु रथेषु रथेषु यात्रिकः उपविष्टः अस्ति आं शोभनम् इदानीं स्त्रीलिङ्गे कथं भवति पठन्त्यां पठन्त्योः पठन्तीषु अवगतं वा इदानीं भवन्तः वदतु गायत् इत्यस्य रूपं कथं भविष्यति गायन्त्यां गायन्त्यो गायन्तीषु वदत् इत्यस्य रूपं वदन्त्यां वदन्त्योः वदन्तीषु शोभनं मिलत् इत्यस्य रूपं मिलन्त्यां मिलन्त्योः मिलन्तीषु शोभनम् इदानीम् अत्र पूजयन्त्यां बालिकायां देवः कृपां प्रदर्शयति इत्थम् एकं वाक्यं वर्तते अस्य द्विवचने करोतु अस्य द्विवचने किं भविष्यति पूजयन्तोः बालिकायोः देवं बालिकयोः देवः कृपां प्रदर्शयति शोभनं पुनः बहुवचने पूजयन्तीषु बालिकासु देवः कृपां प्रदर्शयति शोभनम् इदानीं वयं नपुंसकलिङ्गे अपि यथा पुल्लिङ्गे रूपमस्ति तथैव भविष्यति एतत् पठतु किं वर्तते पुल्लिङ्गे रूपं पठति पठतोः पठत्सु
आम् शोभनं तथैव अत्रापि भविष्यति। इदानीं वयम् अत्र आगच्छामः। प्रवहति जले मकरः अस्ति। जो बह रहे जल में मगरमच्छ है, मकर है। तो अब इसका द्विवचन में कीजिए। करोतु द्विवचने। प्रवहन्त्योः जलयोः प्रवहतोः वदतु। प्रवहतोः अग्रे जलयोः शोभनं किमस्ति तत्र? मकरः अस्ति। मकरः अस्ति। कः वर्तते? मकरः अस्ति। अवगतं वा? अस्तु, इदानीं वयम् अग्रे सरामः। इत्थम् अस्माभिः सप्तसु विभक्तिषु रूपम् अधीतम्। यदि भवन्तः अत्र भवतां निर्धारिते ग्रन्थे यदि भवन्तः पश्यन्ति चेत् यथा किं वर्तते अत्र उद्गच्छतः कोपात् सः कम्पते, अत्र पंचमी विभक्तिः वर्तते। पुनः विकसतः पुष्पस्य सौन्दर्यम् अपूर्वम्, अत्र षष्ठी विभक्तिः अपि वर्तते। पुनः स्पर्धार्थं गच्छताम् एतेषां जयः निश्चितः, अत्रापि षष्ठी विभक्तिः वर्तते। अकार्यं कुर्वति तस्मिन् विवेकः सर्वथा नास्ति। जो बिना अकार्य को करता है उसमें विवेक बिल्कुल नहीं है। यहाँ पे कुर्वति इत्यत्र सप्तमी विभक्तिः दृश्यते। अवगतं वा? अस्माभिः सर्वमेव अधीतम्। इदानीं वयम् अस्य शब्दरूपं पश्यामः। पठन्, पठन्तौ, पठन्तः। मम पृष्ठतः भवन्तः अपि वदन्तु। पठन्तौ पठन्तः। आम्, पुनः द्वितीयायां विभक्त्यां पठन्तं, पठन्तौ, पठतः। पठन्तं पठन्तौ पठन्तः। पुनः तृतीयायां पठता पठद्भ्याम्, अत्र द वर्तते। पठद्भ्यां पठद्भिः। पठता पठते पठद्भ्यां पठद्भ्यः। पठते पठतः पठद्भ्यां पठद्भ्यः। पठतः पठतोः पठताम्। पठति पठतोः पठत्सु। हे पठन्, हे पठन्तौ, हे पठन्तः। नपुंसकलिङ्गे पश्यन्तु। पठन्ति पठन्त्यौ पठन्त्यः। वदन्तु। पठन्ति पठन्त्यो पठन्त्यः। पठन्तीं पठन्त्यौ पठन्तीः। पठन्तीं पठन्त्यो पठन्त्या पठन्तीभ्यां अत्र इकार दीर्घिकारः वर्तते। यतोहि मया त्वरित वेगेन कुर्वन्ती आसम्, अतः एवं जातं। पठन्तीभिः वर्तते, नेट् इत्यतः एव पेस्ट् कृतं वर्तते। पठन्तीभिः वर्तते ईकारः दीर्घः। वदन्तु पठन्तीभिः। पठन्त्यै पठन्तीभ्यां पठन्तीभ्यः। पठन्त्यै पठन्तीभ्यां पठन्तीभ्यः। पठन्त्याः पठन्तीभ्यां पठन्तीभ्यः। पठन्त्याः पठन्त्याः पठन्त्योः पठन्तीनाम्।
पठन्त्याः पठन्त्योः पठन्तीभ्याम् आम् पठन्त्योः पठन्त्यां पठन्त्योः पठन्तीषु पठन्त्यां पठन्त्योः पठन्तीषु हे पठन्ति हे पठन्त्यौ हे पठन्त्यः हे पठन्ति हे पठन्त्योः हे पठन्त्यः अस्तु इदानीं नपुंसकलिङ्गे पठत् इति एव वयं कथयिष्यामः पठत् पठति पठन्ति पठत् पठति पठन्ति पठत् पठति पठन्ति पठत् पठति पठन्ति पुनः इदानीं पुल्लिङ्गे यथा भवति तथैव भविष्यति पठता पठद्भ्यां पठद्भिः पठता पठद्भ्यां पठद्भिः पठते पठद्भ्यां पठद्भ्यः पठते पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठतः पठतोः पठतां पठतः पठतोः पठताम् पठति पठतोः पठत्सु पठति पठतु हे पठत् हे पठति हे पठन्ति हे पठत् हे पठन्ति अस्तु इदानीं यः अभ्यासः प्रदत्तः वर्तते अत्र नास्ति अतीव कठिनं यदि भवन्तः पठिष्यन्ति चेत् एतत् सर्वं यदि पठनं जातं तर्हि भवन्तः सरलतया एव अभ्यासं कर्तुं शक्नुवन्ति वयं सर्वेपि अग्रे सरामः पदसङ्ग्रहे पदसङ्ग्रहे किं वर्तते नश धातुः नाशार्थे उक्तं वर्तते यदि लटलकारे अस्य रूपं भवति चेत् तर्हि अस्य रूपं भवति नश्यति नश्यतः नश्यन्ति नश्यसि नश्यतः नश्यथ नश्यामि नश्यावः नश्यामः तर्हि नश धातोः कर्तरि प्रयोगे नश्यति इति रूपं भवति नुद धातोः किं रूपं भवति वदन्तु नुदति किं रूपं भवति नुदति आम् तनु धातोः किं रूपं भवति तनोति तप धातुः किं रूपं भवति होति आम् तप धातोः तपति त्यज धातोः त्यजति त्यागार्थे वर्तते अस्तु यदापि कर्मणि प्रयोगः स्यात् तर्हि तत्र किं भवति तत्र यक् इत्यस्य आगमः भवति पुनः आत्मनेपदे वयं प्रयोगं कुर्मः यथा नश्यति वर्तते तस्य नश्यते एवं रूपं भविष्यति नश्यते नुद धातोः नुद्यते किं रूपम् अवगतं वा तन् धातोः तन्यते तुप धातोः तुप्यते त्यज धातोः त्यज्यते इत्थमेव लृट् लकारे यदा प्रयोगं भविष्यति नश् धातोः तदा द्विविधं रूपं भवितुम् अर्हति नशिष्यति नङ्क्ष्यति च यतोहि अत्र मया पूर्वमेव उक्तं यद् वेट् वर्तते विकल्पेन इट् वर्तते अतः नशिष्यति नङ्क्ष्यति इत्थं रूपं भविष्यति पुनः नोत्स्यति तनिष्यति तन् धातोः तप्स्यति त्यज धातोः त्यक्ष्यति रूपं भवति तव्यत् प्रत्यये कृते नशितव्यं नष्टव्यं कारणं किं यतोहि वेट् वर्तते पुनः नोत्तव्यं नोदनीयं नोत्तव्यं वर्तते तव्यत् धातोः पुनः यदा अनियर् प्रत्ययः भवति तदा नोदनीयं तन धातोः तनितव्यं तप् धातोः तप्तव्यम् इत्थं रूपं भवति वयम् अग्रे सरामः प्रहेलिकायां प्रहेलिका वर्तते प्रायेण नीचलोकस्य कः करोतीह गर्वताम् आदौ वर्णद्वयं दत्वा ब्रूहि के वनवासिनः अत्र नीचलोके अर्थात् निकृष्टजनानां मनसि कस्मात् वस्तुनः अहङ्कारः उत्पद्यते यतोहि राह इत्यस्य प्रयोगं धनार्थे अपि भवति तर्हि सः वर्तते धनं
तस्य आदौ वर्णद्वयं यदि योज्यते चेत् तर्हि तस्य अर्थः भवति वनवासी। शबरः इत्यस्य अर्थः भवति वनवासी, अतः तस्य अग्रे वयं शब इति योजयामश्चेत् तर्हि भवति शबरः, शबरौ, शबराः, येन शबरी इत्यादिकम् अपि जातम्। अवगतं वा? इदानीं वयम् आगच्छामः सुभाषिते प्रीणाति यः सुचरितैः पितरं सपुत्रो यद् भर्तुरेव हितम् इच्छति तत् कलत्रं तन्मित्रम् आपदि सुखे च समक्रियं यदेतत्त्रयं जगति पुण्यकृतो लभन्ते। अर्थात यस्य कृते यः पितरं प्रीणाति, यस्य पुत्रः तस्मै पितरे प्रियं ददाति सः एव पुत्रः भवति। या पत्नी भर्तुरेव हितम् इच्छति सा एव पत्नी वर्तते। यन्मित्रम् आपदि अपि भवति स तदेव मित्रं भवति। अत्र पञ्चतन्त्रे एव वर्तते यत् एतद् मित्रम् उपरि गच्छति, आपदि न साहाय्यं करोति, अतः एतद् मित्रं नास्ति। एतत् त्रयं यस्य पार्श्वे अपि वर्तते सः पुण्यकृत वर्तते, पुण्यवान् वर्तते। अवगतं वा? अस्तु, वयं संक्षेपेणैव पश्यामः। अग्रे अपि वर्तते गीतायाः श्लोकः। भवान् पुनः एकम् इतोपि श्लोकमासीत्। प्रदानं प्रच्छन्नं गृहमुपगते सम्भ्रमविधिः प्रियं कृत्वा मौनं सदसि कथनं चाप्युपकृतेः अनुत्सेको लक्ष्म्यां निरभिभवसाराः परकथाः सतां केनोद्दिष्टं विषमसि धारा व्रतमिदम्। अत्र अस्य तात्पर्यमिदं वर्तते यत् यदपि भवन्तः प्रदास्यन्ति तत् प्रच्छन्नेन भवेत्, गुप्तेन भवेत्। एवं पुनः यद् अपि भवन्तां गृहे आगच्छति तस्य कृते भवन्तः तस्य स्वागतं कुर्वन्तु। गृहमुपगते सम्भ्रमविधिः। पुनः प्रियं कृत्वा मौनं, भवन्तः प्रियं करोतु, पुनः मौनं भवतु, सदसि मौनं भवतु। कथनं चाप्युपकृतेः। पुनः अनुत्सेको, यदि लक्ष्मी आगच्छति चेत् तथापि निरभिभवसाराः परकथाः सताम्। एतत् सर्वमपि सतां भवति, किन्तु विषमः वर्तते। एतत् कथं वर्तते? यथा असि धारा यत् किं तलवार् इति वर्तते, तस्य धारायां यथा गच्छामः तत्र कष्टं भवति, तथैव अत्रापि कष्टम् अनुभूयते इति अस्माभिः सुभाषितम् अपि अधीतं। गीतायाम् एतानि श्लोकानि वर्तन्ते। यथा इतः वर्तते भवान् इदं श्लोकं वर्तते अर्जुन संवादस्य। तत्र भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदस्तिस्तथैव च तथा अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। इतोपि एकं श्लोकम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु इदम् एतेषां बलं भीमाभिरक्षितम्। एतानि श्लोकानि वर्तन्ते यत् भवताम् अस्माकं श्रीमद्भगवद्गीतायाम् उक्तं वर्तते। इतोपि अस्माकं अद्य निर्धारितः पाठ्यः आसीत् अनुनासिकसन्धिः। अनुनासिकसन्धिः कदा भवति? इदानीं प्रश्नः आगच्छति। अनुनासिकसन्धिः कृते सूत्रं वर्तते यरोनुनासिकेनुनासिको वा। सूत्रं किं वर्तते? अहं संक्षेपेणैव कथयामि, यतोहि मुख्यतया अस्माकं पाठ्यविषयः आसीत् क्षत्रिप्रत्ययः। अनुनासिकसन्धिः कृते सूत्रं किं वर्तते? यरोनुनासिकेनुनासिको वा। वदतु।
यरो नुनासिके नुनासिको वा। अस्तु, अहं कथयामि। अत्र किं भवति? यर् य व र ल झ य म ग ण न झ भ घ ढ ध ज ब ग ड द ख फ छ ठ थ च ट थ अत्र षषस कप षषस षषस इत्येतत् पर्यन्तं यद् अपि भवति तस्य अनुनासिकत्वम् आयाति यदि परे अनुनासिकं स्यात्। अनुनासिक अर्थात् य म ग ण न एते वर्णाः स्यात्। यथा दिक् नाथः, दिक् नाथः। अत्र दिक् नाथः, नाथः। अत्र पश्यन्तु, अत्र ककारः वर्तते, अत्र न अनुनासिकः वर्तते, अतः अस्य ककारस्य किं भविष्यति? पञ्चमे किं भवति? कवर्गं श्रावयन्तु, किं भविष्यति? क ख अग्रे ग घ ङ क ख ग घ ङ पञ्चमवर्णं भविष्यति। अवगतं वा? दिङ् दिङ् नाथः। अवगतं वा? पुनः ज गत्, पुनः नाथः। अत्र किं भवति? जगन्नाथः। जगन्नाथः। अवगतं वा? केवलं किं वर्तते? यदि अत्र पञ्चमवर्णः वर्तते तर्हि अत्र अपि यद् अपि व्यञ्जनं वर्तते तस्य पञ्चममेव भविष्यति। अवगतं वा? अनुनासिकसन्ध्याम् एतदेव वर्तते। अवगतं न वा? आं महोदय। अस्तु, इतोपि ङमुट् सन्धिः अपि आसीत्। ङमुट् सन्ध्यां किं भवति? ङमुट् सन्ध्यां सूत्रं वर्तते ङमो हरस्वादचि ङमुट् नित्यम्। अत्र ङमुट् इति आगमः भवति। मुट् ङमुट् आगमः अर्थात् अत्र ङमुट् इत्यस्य अर्थात् ङुट् णुट् एवं नुट् भवति। यथा सुगण, सुगण णकारे अत्र हलन्तं वर्तते, हलन्त्यः णकारः वर्तते। पुनः अत्र अचि अचि यदि परे वर्तते, अत्र अच् परे वर्तते ईशः, ईशः भवति चेत् तर्हि अत्र किं भविष्यति? अकारस्य परे अत्र ण वर्तते, अस्य द्वित्वं भविष्यति, अर्थात् सुगणनीशः एवं भविष्यति। सुगणनीशः, सुगणनीशः। अवगतं वा? आं महोदय। आम्। अत्र यदि अत्र एवं रूपं भविष्यति, सुगणनीशः। यदि अत्र नकारः अस्ति तर्हि यथा सर्वस्मिन् अपि, सर्वस्मिन् अपि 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 अत्र पश्यन्तु, नकारात् पूर्वम् अच् वर्तते, तदनन्तरम् अपि अत्रापि अच् वर्तते। अत्र ङमो हरस्वात्, अत्र हरस्वः वर्तते, ई जो है वो हरस्व है ना सर्वस्मिन् में ई, और उसके पीछे न है और यहाँ पे अच है, तो इस न को दो हो जाएगा ना, ठीक है? तो हम कहेंगे इसमें सर्वस्मिन् न पी, ठीक है? ऐसा रूप बन जाएगा। स्पष्ट हो गई कि नहीं? इस इत्थम अस्माभिः
अस्य पाठस्य सम्पूर्णता कृता मन्येऽहं। पुनः इतोपि लौकिकन्यायः इत्यादयः वर्तन्ते, किन्तु यतोहि एतत् अत्र बाङ्ग्लाभाषा अपि वर्तते, तत् मया न अवगतः, अतः अत्रैव अहं विरमामि। धन्यवादाः। धन्यवादः महोदय। भवती शैशवजीवनात् यः समयः अस्माकं कृते दत्तवती तत् अस्माकं कृते बहु लाभकारी भविष्यति। धन्यवादः इति पदम् अत्र धन्यवादज्ञापनाय अतीव लघु भवति, तथापि धन्यवादं ज्ञापयामि। शान्तिमन्त्रः। सर्वे भवन्तु सुखिनः, सुखिनः सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्तिः। शिवरात्रिः। पुनर्मिलामः श्वः। शिवरात्रिः। शुभरात्रिः।